सर्वदेवता गायत्री ॐ पुरुषस्य विद्म महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयाद ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः आद ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्दिः प्रचोदया आद तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिप्रचोदयाद ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नषण्मुखप्रचोदया आद ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयाद ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ॐ आद। नारायणाय आदारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयाद ॐ वज्रनखाय विद्महे तीक्ष्णदगृष्ठाय धीमहि तन्नो नारसिगुहप्रचोदया आद ॐ भास्कराय विद्महे महाद्युतिकराय धीमहि तन्नो आदित्यप्रचोदया आद वैशानराय विद्महे लालीलाय धीमहि तन्नो अग्निप्रचोदया आद कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिः प्रचोदया आद महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदया आद ओम साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वप्रचोदया आद ॐ शृदिवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो सायि प्रचोदयाद ॐ शान्ति शान्ति शान्तिः हरिः ॐ